न कंचन वसतौ प्रत्याचीता तद्व्रतम तस्माद्यया कया च विधया बहन्नं प्राप्नुयात् अराध्यस्म अन्नमित्या चक्षते एतद्वै मुखतो औन्नगं राद्धं मुखतोस्म अन्नगं राध्यते एतद्वै मध्यतो औन्नगं राद्धं मध्यतोस्म अन्नगं राध्यते एतद्वा अन्ततो औन्नगं राद्धम् अन्ततो स्म अन्नगं राध्यते य एवं वेद क्षेम इति वाचि योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषी ई समाज्ञाः अथ दैवीः तृप्तिरिति वृष्टौ बलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्ते सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीता प्रतिष्ठावान् भवति तन्मैथ्युपासीता महान् भवति तन्नन मैथ्युपासीता मानवान् भवति तन्नम मैथ्युपासीता नम्यन्ते एस्मै कामाः तद्ब्रह्मेथ्युपासीता ब्रह्मवान् भवति तद्ब्रह्मणः परिमरैत्युपासीता पर्येण म्रियन्ते द्विषन्तसपत्नाः पर्यये एप्रिया आभ्रातृव्याः स यश्चायं पुरुषे यश्चा स एकः स एवंवित अस्मात् लोकात् प्रेत्या, एतमन्नमयमात्मानमुपसङ्क्रम्य एतं प्राणमयमात्मानमुपसङ्क्रम्य एतं मनोमयमात्मानमुपसङ्क्रम्य एतं विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य इमान् लोकान् कामान्निकामरूप्यनुसञ्चरन् एतत् सामगायन्नास्ति हा ऊहा ऊहा ओ अहमन्न अहमन्नादो ओहमन्नादो अहमन्नादः अहग्गश्रोककृदहगश्रोककृदहगश्रोककृत अह